लखीमपुर खीरी प्रकरणे दुरापादिते मृत्यु प्रकरणे उद्घुष्टः मुख्यारोपी आशीषः मिश्रा यह निगडितः। भाजपादलं लखीमपुर मृत्यु प्रकरणं दुःखावहं प्रत्यपादयत्। प्रोक्तं च यत् प्रशासनं स्वीयां भूमिकां निर्वहति। राजस्थाने दलित युवकस्य हत्या प्रकरणे राहुल प्रियंका इत्यनयोः मौनाचरणं तद्दलेन कट्वालोचितम्। देशे आंगारस्य उपलब्धतां सुनिश्चेतुं कोयला मन्त्रालयस्य निरीक्षण समित्याचरितं उपवेशनम्। दिल्ल्यां विद्युतापूर्तिं सुनिश्चेतुं बवाना अथ च प्रगतिकेन्द्रेषु पर्याप्तमात्रायां वात्युपलब्धतायै अपि आश्वासनम्। विदेश व्यवहार मंत्री डॉक्टर सुब्रमण्यम जयशंकरः किर्गिज गणराज्यं कजाकस्थानम् आर्मेनिया चेति देशत्रयस्य 4 दिवसीय यात्रायाम् अद्य प्रतिष्ठते। यात्रावधौ असौ एतद्देशस्य शीर्षनेतृभिः समं मेलिष्यति। देशे प्रवर्तमानं कोविड-19 सूच्यौषधस्य अभियानान्तर्गतं साम्प्रतं यावत् 62,94 कोटि संख्याकानि सूच्यौषधानि वितरितानि। सीरम इंस्टीट्यूट ऑफ इंडिया इत्यनेन ऑक्सफर्ड एस्ट्रोजेनिका इत्याख्या कोविड-19 प्रतिरोधि सूच्यौषधानि ढाकां प्रति प्रेषितानि। अपि च क्रीडावार्तासु इंडियन प्रीमियर लीग इति क्रिकेट स्पर्धा मालिकायाम् अद्य डेल्ही कैपिटल्स दलं चेन्नई सुपर किंग्स इत्येतत् दलं प्रथमे अन्त्यचक्रे सम्मुखीकरिष्यति। अभिवादये, अहमस्मि मुकुलः द्विवेदी। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ वार्ताः विस्तरेण। उत्तर प्रदेशस्य लखीमपुर खीरी इत्यत्र दुरापादिते मृत्यु प्रकरणे उद्घुष्टः मुख्यारोपी आशीष मिश्रः यः निगडितः। इतः प्राक् उत्तर प्रदेश प्रशासनेन अनेन सह पृच्छा कृता। आरोपी आशीष मिश्रः यः प्रातः 10:30 यावत् अपराध एककस्य कार्यालयं सम्प्राप्तः, यत्र हि असौ प्रकरणे अस्मिन् दीर्घकालं यावत् परिपृष्टः। अवधेयम् अस्ति यत् लखीमपुर खीरी प्रकरणे आशीष मिश्रः शुक्रवासरे द्वितीयवारं परिपृच्छायै आहूतः अस्ति। इतः प्राक् आशीष मिश्रः लखीमपुर खीरी इत्यत्र परिपृच्छायै नैव उपस्थितः आसीत्। प्रदेशे प्रचाल्यमानं घटनाक्रमम् आलक्ष्य विपक्षिदलैः राजनीतिकाक्रमणं कृतं। सममेव भाजपादलेन लखीमपुर खीरी इत्यत्र दुरापादिता इयं घटना दुःखावहा प्रतिपादिता। उक्तं च आरोपिणः विरुद्ध्य कठोर कार्याचरणं विधास्यते। लखीमपुर में जो दर्दनाक घटना हुई उस पे हमने स्पष्ट कहा कि वे बेहद दुखद है। माननीय राष्ट्रीय अध्यक्ष जी जेपी नड्डा जी ने भी कहा कि ये दुखद है और हमारी प्राथमिकता ये है जो भी आरोपी हैं उनको बख्शा नहीं जाएगा। मुख्यमंत्री योगी आदित्यनाथ जी ने भी स्पष्ट किया, कोई भी व्यक्ति क्यों ना हो, वो अपने आप को कितना भी रसूखदार क्यों ना समझता हो, लेकिन कानून से ऊपर कोई नहीं है। राष्ट्रीय राजधान्यां दिल्ल्यां विद्युत संकटं समालक्ष्य प्रशासनम् अनवरतं पदक्षेपान् स्वीकरोति। पेट्रोलियम सचिवः समसूचयत् यत् बवाना अथ च प्रगतिस्थात्रेषु च आवश्यकरूपेण वात्यापूर्तिः प्रदास्यते। अपरतः एनटीपीसी इत्येतत् दादरी झज्जर स्थात्रेषु राष्ट्रीय आवश्यकतानुसारम् अंगारापूर्तिं संवर्धयितुं पूर्णोपलब्धतायै च दिङ्निर्देशः प्रदत्तः। अस्मिन्नेव अवसरे कोयला मन्त्रालयस्य नेतृत्वे एकः अन्तःमन्त्रालयसमूहः सप्ताहे वारद्वयम् आङ्गारास्थितं समीक्षते। अवधेयम् अस्ति यत् आङ्गारभाण्डारस्य प्रबन्धनं वितरणं च सुनिश्चेतुं विद्युत् मन्त्रालयेन आगस्ट् मासान्ते एकः समूहः विरचितः आसीत्। अयं समूहः दैनिकरूपेण आङ्गारभाण्डारस्य वितरणं प्रबन्धनं च करोति। एतैः प्रयासैः आगामिनि काले विद्युत्संयन्त्रे आङ्गारभाण्डारस्य क्रमिकनिर्माणे साहाय्यं सम्भाव्यते। आङ्गारभाण्डारं च समेत्य विद्युत् स्थितौ अपि परिष्कारः भविष्यति इति आशस्यते।
विदेशव्यवहारमन्त्री डॉक्टर सुब्रह्मण्यम जयशङ्करः अद्य चतुर्दिवसीय आधिकारिकयात्रायां किर्गिज़ गणराज्यस्य, कजाकस्थानस्य, आर्मीनियायाः यात्रां प्रति प्रतिष्ठते। असौ द्विदिवसीययात्रायाम् अद्य किर्गिज़ गणराज्यं प्राप्स्यति। असौ तत्रत्य विदेशमन्त्रिणं राष्ट्रपतिं च मेलिष्यति। मेलनावधौ कानिचन सहमतिपत्राणि, सहमतिज्ञापनानि च हस्ताक्षरिष्यन्ते इति आशस्यते। डॉक्टर जयशङ्करः अस्य मासस्य 11-12 दिनाङ्के कजाकिस्तानस्य यात्रायाम् अस्ति। नूर सुल्तान इत्यत्र एशियायां विश्वासनिर्माणोपयानां सम्मेलनस्य 6ठे मन्त्रिस्तरीयोपवेशने भागं ग्रहीष्यति। विदेशमन्त्री कजाकिस्तानस्य उपप्रधानमन्त्रिणा विदेशमन्त्रिणा च सह द्विपाक्षिकवार्तां विधातुम् अथ च कजाकनेतृत्वेन सह मेलिष्यति इति आशास्यते। अवधेयमस्ति यत् कजाकिस्तानं CICA इत्यस्य वर्तमान अध्यक्षः अस्ति। आर्यन खान इत्येतं समेत्य अन्यारोपिणां विरुद्धं प्रचल्यमानस्य मादकद्रव्यप्रकरणस्य सन्दर्भे NCB इत्येतेन अन्वीक्षणविभागेन एकं वार्ताहरसम्मेलनं कृतम्। NCB इत्येतेन अन्वीक्षणविभागेन स्पष्टीकृतं यत् अन्वीक्षणानन्तरम् एव विभागेन कार्यवाही कृता। विभागस्य अतिरिक्तमहानिदेशकेन उक्तं यत् विभागेन सहसा अन्वीक्षणे मादकद्रव्याणि प्राप्तानि। तेन इदमपि कथितं यत् अस्मिन् प्रकरणे निगडितेषु 14 जनेषु 6 जनाः विमोचिताः। अभियुक्तों द्वारा किए गए खुलासे और उनके बयान के आधार पर 6 और ऑपरेशन कंडक्ट किए गए। जो बाद में हुए हैं 6 फॉलोअप सीजर्स, उसमें 10 आदमियों को हम लोगों ने गिरफ्तार किया है और विभिन्न प्रकार के ड्रग जैसे एक्सटेसी, मेफेड्रॉन, हाइड्रोपोनिक वीड, चरस वगैरह इनसे बरामद हुए हैं। लगातार हो रही गिरफ्तारियां और ड्रग की रिकवरी इस ओर इंगित करती हैं कि ये एक बहुत बड़ा नेटवर्क है और हमारी युवाओं को बुरी तरह प्रभावित कर रहा है। इस केस का अन्वेषण जारी है और आने वाले समय में हम सभी इस पूरे गिरोह का पर्दाफाश कर सकेंगे। अतिरिक्त महानिदेशकेन ज्ञानेश्वर सिंहेन इदमपि उक्तं यत् विभागः निष्पक्षरूपेण अन्वीक्षणं कुर्वन् अस्ति। NCB के खिलाफ लगाए गए सारे आरोप निराधार हैं और प्रीजुडिस्ड हैं। जो भी स्टेटमेंट हैं वो अजम्पशन के आधार पर दिए गए हैं। जो भी डॉक्यूमेंट और रिकॉर्ड है उसमें विधि द्वारा स्थापित पूरी प्रक्रिया को फॉलो करते हुए NCB ने कागजात बनाए हैं और वो एक माननीय न्यायालय के सामने प्रस्तुत किए गए हैं और आने वाले समय में प्रस्तुत किए जाएंगे। NCB अपना काम बहुत ही प्रोफेशनल तरीके से, निष्पक्ष रूप से, निष्काम भाव से कर रही है, जो कि लीगली पारदर्शी है और बिना किसी भेदभाव के, बिना किसी विद्वेष के है। कोविड-19 इति वैश्विकसङ्क्रमणोन्मूलनाय भारतम् अनवरतं स्वीयं लक्ष्यं प्रति विवर्धेततराम्। देशे साम्प्रतं यावत् 62,94,कोट्यधिकेभ्यो जनेभ्यः कोरोनासङ्क्रमणप्रतिरोधिसूच्यौषधानि प्रदत्तानि। एतस्मिन् 68,कोट्यधिकानि प्रथममात्रिकसूच्यौषधानि, 62,60,26,कोटिसङ्ख्याकं यावत् द्वितीयमात्रिकानि सूच्यौषधानि अस्ति सम्मिलितानि। केन्द्रीय स्वास्थ्यमन्त्रालयः यः समसूचयत् यत् 60,00,000 सूच्यौषधानि प्रदत्तानि। अवधेयमस्ति यत् देशस्य सर्वाधिकसंवेदनशीलसमूहस्य कोरोनासङ्क्रमणात् विमोचनाय व्यापकसूच्यौषधाभियानस्य उच्चस्तरीया समीक्षा अनवरतं विधीयते। सीरम इंस्टीट्यूट ऑफ इंडिया इत्येतत् समवायद्वारा प्रेषितानि ऑक्सफोर्ड एस्ट्रोजेनिका इत्याख्यानि 10,00,000 सूच्यौषधानि यः शनिवासरे बांग्लादेशस्य राजधानीं ढाकां सम्प्राप्तानि। अयं तृतीयावसरः अस्ति यदा भारतेन बांग्लादेशाय सूच्यौषधानि प्रेषितानि। साम्प्रतं यावत् 80,00,000 सूच्यौषधानि बांग्लादेशाय प्रेषितानि।
प्रधानमन्त्रिणं नरेन्द्रमोदिनम् अथ च डेन्मार्क देशीयं प्रधानमन्त्रिणं च अन्तरा द्विपाक्षिकवार्तानन्तरं विदेशमन्त्रालयः एतद्विषये ह्यः वार्ताहरान् समबोधयत्। विदेशमन्त्रालयः समसूचयत् यत् डेन्मार्क देशे प्रायः 60 संख्याकाः भारतीयसमवायाः मुख्यरूपेण सूचनासञ्चारप्रौद्योगिकीक्षेत्रेषु कार्यरताः सन्ति। डेन्मार्क देशीयः प्रधानमन्त्री मेटे फ्रेडरिक्सन वर्या अवोचत् यत् भारतीयसमवायानां स्वागतम् अस्ति, ते डेन्मार्क देशे अवसरलाभं प्राप्नुयुः। There are a large number of Indian professionals, doctors, engineers, IT experts who are working in Denmark, and today the Danish Prime Minister also welcomed more companies to come to Denmark, and this is something that is welcomed by them. विदेश मंत्रालये सचिवः रीनतः संधुः प्रत्यपादयत् यत् डेन्मार्क देशीय प्रधानमंत्री मेटे फ्रेडरिक्सन वर्या भारतद्वारा जलस्य गार्हस्थ्यापूर्ति, नवीकरणीयोर्जा, जलवायु परिवर्तनं सम्मुखीकर्तुं संस्थापितानि लक्ष्यानि चेति विषयान् आलक्ष्य प्रभाविता अस्ति। सा भारतस्य सूच्यौषधाभियानस्य अपि प्रशंसां कृतवती। During today's meeting, Prime Minister Frederiksen conveyed to our Honorable Prime Minister that she was deeply impressed by the ambitious targets set by India for supply of household water, renewable energy, and for combating climate change, and the way India has been achieving many of these targets. She also praised India's vaccination drive and mentioned that the numbers and the scale on which the vaccination campaign was conducted was truly remarkable. एस्ट्रोनॉटिकल सोसाइटी ऑफ इंडिया इत्येषा समितिः रक्षानुसंधान विकास संघटनस्य अध्यक्षं डॉक्टर जी सतीश रेड्डी इत्येतं प्रतिष्ठितेन आर्यभट्ट पुरस्कारेण पुरस्कृतवती। एषः पुरस्कारः भारते अंतरिक्षक्षेत्रे उत्कृष्टयोगदानार्थं प्रदीयते। पुरस्कार समारोहः शनिवासरे बेंगलुरु नगरस्य UR राव सैटेलाइट सेंटर इत्येतस्मिन् स्थले आयोजितः अभवत्, यस्मिन् इसरो, DRDO, शैक्षणिकसंस्थानानां च प्रतिभागिनः भागं गृहीतवन्तः। डॉक्टर जी सतीश रेड्डी इत्येषः वायवीय प्रौद्योगिक्यः, प्रक्षेपास्त्र प्रौद्योगिक्याः च अनुसंधान विकास क्षेत्रे अग्रगण्यः अस्ति। तेन सामरिक प्रक्षेप्यास्त्र प्रणालीषु महद् योगदानं प्रदत्तम् अस्ति। सममेव असौ महत्वपूर्ण रक्षा प्रौद्योगिक्याम् आत्मनिर्भर भारतं सम्पादयितुं योगदानं कृतवान्। तेन सुदृढं रक्षा विकासम् उत्पादन पारिस्थितिकी तंत्रं च स्थापयितुम् एका व्यवस्था स्थापिता। ध्यानास्पदं तथ्यमिदं यत् एस्ट्रोनॉटिकल सोसाइटी ऑफ इंडिया इत्येषा समितिः प्रौद्योगिक्योपवेशनानि आयोज्य अंतरिक्ष संबद्ध सूचनां जनेभ्यः प्रददाति। इंडियन प्रीमियर लीग इति क्रिकेट स्पर्धा मालिकायाम् अद्य ऋषभ पंत इत्यस्य नेतृत्वे डेल्ही कैपिटल्स दलम् अथ च पूर्व भारतीय क्रिकेट दलनायकस्य धोनी महेंद्र सिंहस्य नेतृत्वे चेन्नई सुपर किंग्स इत्येतत् दलम् अद्य स्पर्धा मालिकायाः प्रथमे अन्त्यचक्रे परस्परं सम्मुखीकरिष्यति। स्पर्धेयं दुबई इंटरनेशनल क्रिकेट क्रीडाङ्गणे क्रीडिष्यते। अवधेयम् अस्ति यत् दिल्ली कैपिटल्स दलम् एषमः स्पर्धा मालिकायां 20 अंकैः सह शीर्षस्थानं भजते, अपरतः 18 अंकैः सह द्वितीयं स्थानं भजते। विजेतृदलं निर्णायकचक्रे स्थानं सुनिश्चेष्यति। प्रियदर्शकाः, भवतां समेषां वैश्विकी साप्ताहिक संस्कृत पत्रिकायाः वार्तावल्याः अभिनवस्य अंकस्य पुनः प्रसारणम् अधुनैव अस्य वार्ता संस्करणस्य अनन्तरं डीडी न्यूज़ वाहिन्या भविष्यति। अवलोकयन्तु तावत् रमणीयाम् इमां वार्तावलीम्। तस्मात् कल्याणमाचरे। It is the technical language of Navya Nyaya and the way the Shabdabodha is expressed, which is more relevant for computers and not the Sanskrit language.
एतत् वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। भूयात् तावत् शुभं मङ्गलम्।